वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चज्ञानजं भिन्नं तस्मै पाणिनये नमः। अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता वेदानामुपकाराय तस्मै पाणिनये नमः। नमः सभायै सर्वेभ्यो नमः। अखिल भारतीय व्याकरण शास्त्र प्रशिक्षण वर्गः गतमासस्य नवविंश दिनाङ्काद् विंश दिनाङ्काद् आरभ्य एकोनविंशं दिनाङ्कं यावत् प्रचलन् अस्ति। वर्गः साम्प्रतं समाप्तिं प्रति अस्ति। नैके विद्वांसः महान्तः पंडिताः शास्त्रज्ञाः विशिष्टाः वक्तारः अथ च अध्यापयितारः अत्र समागत्य व्याकरणशास्त्रस्य अत्यन्तं गूढतमानि तत्त्वानि छात्रान् अबोधयन्। तस्मिन्नेव क्रमे अस्य सर्वस्यापि प्रकल्पस्य कार्यक्रमस्य अस्माकं विश्वविद्यालय द्वारा त्रिषु परिसरेषु शास्त्रवर्गाः आयोज्यन्ते। तेषां सर्वेषां वर्गाणां ये सन्ति संरक्षकाः, येषां मार्गनिर्देशने इमे वर्गाः सञ्चरन्तः सन्ति। अस्माकम् अस्ति काचित् मण्डली, शास्त्रपोषक मण्डली। तस्याः मण्डल्याः ये अध्यक्षाः सन्ति ते अद्य अस्माभिः सौभाग्यात् सम्प्राप्ताः सन्ति। तादृशाः आचार्याः प्रोफेसर काई देवनाथन महोदयाः बहुदूरात् अत्र वर्गं प्रति समायाताः सन्ति। एते आचार्याः वस्तुतः सर्वशास्त्रविदः सन्ति। महान्तः वेदान्तिनः, नैयायिकाः, वैयाकरणाः। एतेषां सर्वेषु शास्त्रेषु अप्रतिहत गतिः वर्तते। कर्नाटक संस्कृत विश्वविद्यालयस्य कुलपतिचराः सन्ति। एते आचार्याः सम्पूर्तिसत्रे मुख्यातिथ्यं बोढुम् अत्र समागताः सन्ति। तस्मात् प्राक् एतेषाम् आचार्याणां विशिष्टं व्याख्यानम् अस्माभिः श्रोष्यते। वयम् आचार्याणां वर्गपक्षतः, केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः, अस्माकं कुलपति महोदयानां पक्षतः, अस्माकं निदेशक पक्षतः अथ च सर्वेषां सदस्यानां पक्षतः हार्दं स्वागतम्, अभिनन्दनं च व्याहरामः। देवप्रयाग परिसर पक्षतः अथ च श्रृंगगिरि परिसर पक्षतः अपि आचार्याणां स्वागतम् अस्माभिः व्याहरियते। इदानीम् औपचारिकं किञ्चित् स्वागतीकर्तुम् अहम् अस्माकं वर्ग संयोजकान् अथ च राष्ट्रीय संयोजकान् सादरं प्रार्थये। आचार्याणां सम्मानवस्त्र प्रदानेन मालया च स्वागतं व्याहरन्ति। हेलो हेलो। साक्षात् आचार्याः सादरं प्रार्थ्यन्ते यत् स्वकीयेन मार्गदर्शनेन कृपया अस्मान् उपकुर्वन्तु। हेलो। कृपया देवप्रयाग परिसरस्य अथ च श्रृंगगिरि परिसरस्य वीडियो ऑन भवतु। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं अत्र विद्यमानाः समन्वयकाः आचार्याः कुलदीप शर्मा महाभागाः अत्र वर्गस्य प्रवचनकर्तारः विशिष्टाः विद्वांसः झोपाह्वाः गणेश्वर महाभागाः अन्ये च विद्वांसः विष्णुकान्त पाण्डेय महाभागाः विद्वांसः व्याकरणशास्त्रस्य
अध्ययनार्थं समवेताः अस्माकं प्रियाः छात्राः। प्रथमे हि विद्वांसः वैयाकरणाः। व्याकरणमूलत्वात् सर्वशास्त्राणाम् इति हि साहित्यविदः अलङ्कारविदः वदन्ति। अतः व्याकरणं सर्वेषु शास्त्रेषु मूर्धन्यं भवति। अत एव शक्तिग्राहकेषु व्याकरणं मूर्धन्यं स्थानं वहति। अतः व्याकरणशास्त्रम् अवश्यम् अध्येयम्। अस्मिन् व्याकरणशास्त्रे कञ्चन विषयमहं भवतां सविधे वक्तुम् इच्छामि। व्याकरणशास्त्रं प्रमाणं वा न वा इति कश्चन विचारः। अयं विचारः किमर्थमस्ति? व्याकरणशास्त्रः प्रमाणमेव, तत्र विवादः अस्ति वा इति चेत् वस्तुतः विवादः नास्ति। तथापि दृढीकरणार्थम् अस्य प्रामाण्य रक्षणार्थं कश्चन प्रयासः क्रियते। न हि करिणीदृष्टे चीत्कारेण तम् अनुमिमते अनुमातारः इति उक्तवन्तः एव आचार्याः वाचस्पतिमिश्राः। प्रत्यक्षपरिकलितमप्यर्थम् अनुमानेन बुभुत्सन्ते तर्करसिकाः इत्यप्याहुः। एवञ्च व्याकरणशास्त्रस्य प्रामाण्ये दृढे सत्यपि पुनः तस्य प्रामाण्य दृढीकरणार्थं युक्तयः प्रदर्श्यन्ते। इदमेव शास्त्रे मननम् इत्युच्यते। श्रोतव्यः मन्तव्यः इत्युच्यते किल। श्रवणानन्तरं मननं भवति। अस्तु, व्याकरणशास्त्रस्य प्रामाण्यं नास्ति इति केचन वदन्ति किल। तत्र युक्तयः सन्ति। संक्षेपेण ताः युक्तिः अहं वदामि। एतत् सर्वं किमर्थं भवति? आनन्दाय भवति। तदनन्तरं व्याकरणशास्त्रं प्रमाणम् इति निश्चीयते चेत् आनन्दस्य आधिक्यं भविष्यति। पश्यन्तु, व्याकरणशास्त्रं किमर्थं भवति? साधुशब्दज्ञानार्थं भवति, साधुशब्दप्रयोगार्थं च भवति। व्याकरणशास्त्रेण नियमद्वयं क्रियते। गवादयः एव साधवः, न गाव्यादयः इति एकः शब्दस्वरूपनियमः। द्वितीयः नियमः गोशब्दादयः एव प्रयोक्तव्याः, न गाव्यादिशब्दाः इति प्रयोगाश्रितः नियमः। इति नियमद्वयं व्याकरणेन क्रियते। एतत् नियमद्वयमपि व्याकरणेन किमर्थं कर्तव्यम्? लोके साधुशब्दप्रयोगः कर्तव्यः इति व्याकरणेन उच्यते वा? वेदे साधुशब्दप्रयोगः भवेदिति व्याकरणेन उच्यते वा इति चेत् वेदविषये व्याकरणस्य कापि प्रवृत्तिर्नास्ति। भद्रं कर्णेभिः शृणुयाम देवाः। कर्णेभिः इत्यस्ति। ब्राह्मणासः पितरः सोम्यासः इत्यस्ति। ब्राह्मणासः देवासः सोम्यासः इति प्रयोगः वेदे वर्तते। एतादृशः बहवः प्रयोगाः सन्ति वेदे। तत्र व्याकरणं न प्रवर्तते। लोके यः प्रयोगः वर्तते तत्र
व्याकरणशास्त्रं किमपि कर्तुं न शक्नोति। यतः भगवान् भाष्यकारे एव अवदत् लोकतः अर्थप्रयुक्ते, लोकतः इति पूर्वेण अन्वयी अर्थप्रयुक्ते इत्युक्तवान्। अर्थानुरोधेन प्रयोगः क्रियते। तत्र इदानीं लौकिकाः प्रयुञ्जते यथेच्छम्, अस्माभिः नियन्तुं शक्यन्ते ते न। प्रायः अपशब्दान् एव बहून् प्रयुञ्जते लौकिकाः, बहवः अवगच्छन्ति च, साधुशब्दप्रयोगे कदाचित् नावगच्छन्ति अपि। तर्हि व्याकरणेन किं क्रियते? न तथा नास्ति। साधुशब्दाः एव प्रयोक्तव्याः, न असाधुशब्दाः। साधुर्भाषितव्यम् इति कश्चन नियमः। अतः गवादयः एव साधवः इति नियमार्थं व्याकरणम् एव इति शब्दः अस्ति किल। मीमांसाशास्त्रे नियमो नाम अयोगव्यवच्छेदः, व्याकरणशास्त्रे नियमो नाम अन्ययोगव्यवच्छेदः। तत्र नियमः क्रियते, गवादयः एव साधवः शब्दस्वरूपे नियमः क्रियते इति चेत् किं नाम साधुत्वं? साधुत्वं नाम किं? न जातिः। साधुत्वम् इति काचन जातिर्नास्ति। जातिः इति कथं वक्तुं न शक्यते चेत् गोशब्दः साधुः, गावीशब्दः साधुर्न इति कथं वक्तुं शक्यते? साधुत्वं न जातिः, न अनपभ्रष्टत्वं साधुत्वम् इति चेत् तदपि नास्ति। अनपभ्रष्टः गोशब्दः घटं बोधयति वा? घटे साधुर्वा? न, तथा नास्ति। शक्त्या अर्थप्रतिपादकः साधुः इति चेत् शक्त्या अर्थप्रतिपादकः गोशब्दः अश्वं बोधयति वा? तदपि नास्ति। अपि च अयं शब्दः अस्मिन् अर्थे शक्त्या प्रतिपादकः चेत् साधुः इति चेत् गावी शब्दः अस्ति, सोऽपि अर्थं प्रतिपादयति, शक्त्या न प्रतिपादयति, तस्य साधुत्वं न स्यात्। तत्र प्रश्नः, गावी शब्दः साधुः न भवेद्वा? न भवतु, तेन किं? गावी शब्दः साधुः इति केन उक्तं? साधुरेव। कुतः? गावी शब्दप्रयोगे अर्थज्ञानं भवति किल। हिंदी भाषायां गाय शब्दः प्रयुज्यते। भवताम् अर्थज्ञानं भवति वा न वा? भवत्येव। तर्हि अर्थज्ञाने जाते सति अयं शब्दः असाधुः कथं भवति? व्याकरण अनुगतत्वं साधुत्वम् इति वदामः। तर्हि वचन्ति इति प्रयोगः साधु स्यात्। वचन्ति, पचन्ति इति वद वचन्ति इति प्रयोगः साधु स्यात्। वच परिभाषणे यदि धातुः अन्त भवति झोन्तः। वचन्ति इति प्रयोगः साधु स्यात्। कोऽपि प्रयुङ्क्ते वा वचन्ति इति? न प्रयुङ्क्ते। न व्याकरण अनुगतत्वे सति प्राच्यैः प्रयुज्यमानत्वं, शिष्टैः प्रयुज्यमानत्वम् इति चेत् कृष्णशंवासः इति वेदे प्रयुज्यते। तत्र वार्तिककारः कुमारिलभट्टः वदति, न हि व्याकरणशतेनापि अनवगतः अर्थः कृष्णशंवासः इत्यत्र ज्ञायते इति। कृष्णदशा यस्य तत् कृष्णदशम् इति वक्तव्ये वेदो वक्ति कृष्णशम्। तत्र पश्यतु, लौकिकम् उदाहरणं किञ्चित् वदामि। कालिदासस्य प्रयोगः त्र्यम्बकं संयमिनं ददर्श। कालिदासः वदति, इयम् आदेशः आगतः किल, तत्र इयम् आदेशः आगतः। परन्तु वेदः कथमस्ति? त्र्यम्बकं यजामहे। कः साधुः अनयोर्मध्ये? उभयोऽपि साधु इति वक्तुं शक्यते।
एवं वैयाकरणानां मध्ये मतभेदः वर्तते। अहं दोषान् वदामि पूर्वपक्षरीत्या, सर्वेषामपि समाधानं वक्ष्यामि। भाष्यकारः वदति सिद्धे शब्दार्थ संबंधे लोकतः अर्थ प्रयुक्ते शास्त्रेण धर्म नियमः यथा लौकिक वैदिकेषु इति। सिद्धे शब्दार्थ संबंधे, सिद्ध शब्दः नित्यपरः, शब्दो नित्यः, अर्थो नित्यः, संबंधोपि नित्यः। यथा औत्पत्तिकस्तु शब्दस्य अर्थेन संबन्धः इति जैमिनि सूत्रे औत्पत्तिक इति नित्यं ब्रूमः इति शबरस्वामिना उक्तं, तद्वत् अत्रापि शब्दो अथवा सिद्धः स्थिते इत्येव अर्थः स्वीक्रियतां, कापि अनुपत्तिर्नास्ति। शब्दोपि सिद्धः, अर्थोपि सिद्धः, संबंधोपि सिद्धः लोकतः सिद्धे अर्थप्रयुक्ते धर्माय साधुनियमः। तत्र धर्माय साधुनियमः इति उच्यते किल, तत्र धर्माय नियमः, धर्मनियमः इत्यपि अन्यत्र प्रयुक्तमस्ति। तत्र धर्मनियमः नाम धर्मस्य नियमः इत्यर्थो वा इति चेत् षष्ठीसमासः एव, षष्ठीसमास एव धर्माय नियमः इति तु न भवति। अत्र भाष्यकारेण तथा पठितं, परन्तु धर्मनियमः इत्युच्यते अन्यत्र। षष्ठीसमास एव, चतुर्थी न भवति। चतुर्थी तदर्थार्थ इति सूत्रमस्ति, अत्र प्रकृतिविकृतिभावे एव चतुर्थी समासः विहितः। अत्र तु सम्बन्धसामान्ये षष्ठी भवति, विवक्षया प्रकृतिविकृतिभाव भिन्नः सम्बन्धः लभ्यते इति स्थितिः। प्रकृते पश्यामः, भाष्यकारेण किम् उक्तमस्ति, लोकतः सिद्धे अर्थप्रयुक्ते। एतत् सर्वम् अर्थप्रयुक्तं नाम अर्थप्रतीत्यनुरोधेन प्रयुक्तम्। अयं शब्दः उच्यते चेत् अयम् अर्थः ज्ञायते इति तु अस्माभिः ज्ञायते, तदनुसारेण शब्दप्रयोगः क्रियते। तर्हि नियमः धर्माय साधनियमः। तत्र पक्षभेदः दृश्यताम्। वार्तिककारः उक्तवान् प्रयोगाश्रितः नियमः, प्रयोगेण धर्मो भवति इत्युक्तवान्। भाष्यकारः उक्तवान् धर्मस्वरूप शब्दस्वरूपज्ञानेन, साधु शब्दस्वरूपज्ञानेन धर्मो भवति। धर्मो नाम अदृष्टं पुण्यं भवति इति भाष्यकारः उक्तवान्। तयोर्मध्ये विरोधः अस्ति। न केवलं तत्, व्याकरणशास्त्रे एव परमं प्रमाणं किमस्ति, सूत्रं। यथोत्तरं मुनीनां प्रामाण्यम् इति अस्ति, परन्तु आचार्यशब्देन पाणिनिरेव व्यवह्रियते तत्र। अस्तु, जनिकर्तुः प्रकृतिः इति पाणिनिः सूत्रयामास। जनिकर्तुः प्रकृति नाम इक्स्तिपौ धातुनिर्देशे भवति किल। जनिः, जनि प्रादुर्भावे इति धातुः, इका निर्देशः, जनिकर्तुः प्रकृतिः। जनिकर्तुः, जनेः कर्ता कः भवति, जननस्य कर्ता। अपादानसूत्रं जनिकर्तुः प्रकृतिः। ब्रह्मणः प्रजाः प्रजायन्ते, तत्र तु महान् विचारः अस्ति। तार्किकाः निमित्तमपि जनिकर्तृ शब्देन स्वीकुर्वन्ति, अन्येन स्वीकुर्वन्ति, उपादानमेव स्वीकुर्वन्ति। शृङ्गात् धनुर्जायते। अस्तु, परन्तु इदं सूत्रं त्यक्तुं शक्यमिति बभाषे भाष्यकारः। इदम् अन्यत्र भवतु। जनिकर्तुः प्रकृतिः इति न, शब्दस्य कर्ता कथं भवति, धातुनिर्देशे किल इदं। न जनिशब्दस्य अर्थे तात्पर्यं जननकर्ता इति।
तत्र प्रश्नः भवति त्रिजगाभ्यां तत्र कर्तरि च इति षष्ठीसमासनिषेधः कृतः तर्हि जनिकर्तुः प्रकृतिः इति कथं प्रयुक्तं पाणिनिना एवं तत्र वाक्ये शक्तिः स्वीक्रियते स्फोटविषये स्फोटविषये हरिणा किं कृतं हरिणा स्फोटविषये वस्तुतः स्फोटविषये भाष्यकारेण भाषितं तथापि विस्तृतरूपेण भगवता भर्तृहरिणा भाष्य तत्र पद्यरूपेण कृतमस्ति तत्र किम् उक्तम् अखण्डवाक्यस्फोटः एव स्वीकर्तव्यः इत्युक्तं भगवत्स्फोटः अखण्डवाक्यस्फोटः एव प्रामाणिकः इत्युक्तं तत्र तु सर्वेपि दार्शनिकाः उत्प्लुत्य स्फोटः कथं भवति इति वदन्ति भवतु स्फोटविषये विचारः इदानीं मास्तु स्फोटविषये कः दोषः भवति इत्युक्तौ वाक्यस्य शक्तिः स्वीकर्तव्या भवति एतदनन्तरम् अपि अन्ये प्रश्नाः सन्ति इदं व्याकरणशास्त्रं निर्मूलं व्याकरणं स्मरणं स्मृतिः स्मृतेः कथं प्रामाण्यं भवति वेदमूलकत्वेन प्रामाण्यम् अत्र वेदः कः अस्ति मूलभूतः वेदः मूलभूतः वेदः कोऽपि नास्ति व्याकरणशास्त्रस्य एते तु वैयाकरणाः अत्र उपविष्टाः ते किं भवति एवं व्याकरणशास्त्रस्य विषये दोषारोपणं भवति ते तु सम्यक् जानन्ति तत्र व्याकरणशास्त्रं तु चालयितुमेव न शक्यते इति ते अतः एव सन्तुष्टाः एव दृश्यन्ते तत्र व्याकरणशास्त्रे निर्मूलत्वम् उच्यते मूलं किं वेदः किमर्थं वेदः वेदः किमर्थं व्याकरणशास्त्रस्य मूलं व्याकरणशास्त्रं निर्मूलं कुतः वेदमूलकत्वाभावात् लौकिकशब्दानां कृते व्याकरणमस्ति वा वैदिकशब्दानां कृते व्याकरणमस्ति वा विभज्य विचारं कुर्मः वैदिकशब्दास्तावत् मात्रा अपरित्यागेन वैदिकैः संरक्षिताः वर्तन्ते तत्र व्याकरणं किं करिष्यति वैदिकशब्दानां वैदिकपदानां वैदिकवाक्यानां च रक्षणं तावत् अध्येतृभिरेव क्रियमाणं दृश्यते तत्र व्याकरणं किमपि न करोति लौकिकपदानां रक्षणार्थं व्याकरणम् अपेक्षितम् इति चेत् तदपि नापेक्षितं लौकिकपदानि स्वयमेव आगतानि सन्ति केन रक्षितानि अत्र अतः व्याकरणं निर्मूलं न तथा नास्ति तस्मादेषा व्याकृता वागुद्यते इति वेदः वदति तत्र तामिन्द्रो मध्यतो वक्रम्य व्याकरोत् तस्मादियं व्याकृता वागुद्यते तस्मात् सकृदिन्द्राय मध्यतो गृह्यते द्विर्वायवे द्वौ हि सवराववर्णीता इति तैत्तिरीये वर्तते षष्ठकाण्डे इन्द्रः व्याकरणं कृतवान् अत एव ऐन्द्रव्याकरणम् इत्युच्यते अतः व्याकरणं कृतमस्ति किल तत्र उच्यते व्याकरणं कृतवान् इत्यस्य कोऽर्थः वैदिकशब्दानां स्वरूपरक्षणं कृतवान् इत्यर्थः तावता लौकिकशब्दानां विषये व्याकरणस्य अपेक्षा नास्ति वैदिकशब्दाः ये सन्ति तान् शब्दान् यथावत् इन्द्रः रक्षितवान् इत्यर्थः तर्हि तु वैदिकशब्दानां कृते व्याकरणम् अपेक्षितं किल इति चेत् तथा नास्ति स्वरवर्णादिविषये सः रक्षणं कृतवान् तत्र स एव स्वरः स एव वर्णः इति एवमादयः बहवः प्रश्नाः सन्ति अतः व्याकरणशास्त्रम् अप्रमाणम् इति सामान्यतः संग्रहेण पूर्वपक्षः अत्र सिद्धान्तः उच्यते अहं तु सुलभतया वदामि इति मन्ये कष्टम् अस्ति चेत् पृच्छन्तु
समाधानं तु अवश्यं द्रष्टव्यम्। शेखरे उक्तं वा? गुरुचरणे पूर्वपक्षम् उपस्थापितम् एवं एवं पूर्वपक्षिणाम् एवं प्रश्नाः भवितुम् अर्हन्ति। तेषां प्रश्नानां समाधानं गुरुचरणे इदानीं एवं व्याकरणस्य अप्रामाण्यं व्याकरणस्य अप्रामाण्यं तत्र श्रुतेः मूलं न वर्तते। इदानीं पूर्वपक्षः गुरुचरणे इदानीं सिद्धान्तः उपस्थाप्यते व्याकरणेऽपि श्रुतेः प्रामाण्यं वर्तते। एतत् सत्यम्। अत्र तु वेदे अनवानम् इति कश्चन शब्दः वर्तते। अनवानं तत्र यज्ञप्रयोगे अनवानं वक्तव्यम् इति। अनवानं नाम एकश्वासेन वक्तव्यम् इति। पूर्वपक्षः उच्यते चेत् किञ्चित् त्यज्यते चेत् सर्वेषां भ्रमः भविष्यति। अतः सिद्धान्तः झटिति वक्तव्यः, एकश्वासेन वक्तव्यः। अत्र पश्यन्तु, व्याकरणशास्त्रम् अप्रमाणमिति भवता उक्तम्। एकैकशः समाधानं ब्रुमः। गवादयः एव साधवः, न गाव्यादयः। एवं गवादिशब्दैरेव भाषितव्यं, न गाव्यादिशब्दैः इति अस्ति। प्रथमतः एकैकस्य समाधानं वदामि। साधुत्वं निर्वक्तुं न शक्यते इति भवता उक्तं। तस्य निर्वचनं प्रथमतः कुर्मः। साधुत्वं प्रमितया वृत्त्या अर्थप्रतिपादकत्वम्। प्रमितया वृत्त्या नाम वृत्तिः शक्तिः लक्षण गौणी त्रिषु अन्यतमा वृत्तिः मया मीमांसकरीत्या उच्यते। तत्र खण्डदेवाचार्यस्य मतमनुसृत्य मया उच्यते। सः महान् भाष्यभक्तः। तद्वत् भाष्यभक्तिः बहूनां वैयाकरणानामपि नास्ति। तथा भाष्ये तस्य तावती भक्तिरस्ति। तेन इदम् उक्तमस्ति, प्रमितया वृत्त्या अर्थप्रतिपादकत्वम् इति। प्रमिता वृत्तिः शक्तिर्वा लक्षणा वा गौणी वा। सिंहो माणवकः इत्यत्र अपि साधुत्वमस्ति। सिंहशब्दस्य साधुत्वमस्ति। अत्र पृच्छन्ति अनवभ्रष्टत्वम् अनादित्वे सति वाचकत्वम् इत्यादिकमपि लक्षणं भवितुम् अर्हति किल इत्येतत् महान् विचारः कृतः। तत्सर्वं न वदामि, परन्तु प्रमितया वृत्त्या इत्युक्तं किल, अत्र कश्चन अंशः वक्तव्यः। देवदत्तः यज्ञदत्तः इति नामकरणम् अस्ति। तत्र शक्तिरस्ति वा न वा, शक्तिरस्ति वा गौणी अस्ति वा इति चेत् पुत्रादि नामकरणे गृह्येषु नियमश्रुतेः अनादिशक्तिता संज्ञास्वपि नैव विरुध्यते इति हरिकारिका। तत्रापि शक्तिः अस्ति इति आह भर्तृहरिः। तर्हि टी घु भम इति अस्ति किल, अचोन्त्यादि टी घु घु शब्दस्य एचि भम इति अस्ति। दाधाघ्वधा इति अस्ति किल, घु घी एतादृशशब्दाः, नदी प्रभृतयः पारिभाषिकशब्दाः व्याकरणे सन्ति। तेषां साधुत्वम् अस्ति वा इति चेत् नैव साधुत्वम् इत्याह भगवान् हरिः। उक्तवान् यास्त्वेताः स्वेच्छया शब्दाः क्रियन्ते टिगुबाधयः तेषां नैवास्ति साधुत्वं, नैव ताः साधवः मताः इत्याह। साधुत्वमेव नास्ति इत्युक्तवान्। परन्तु खण्डदेवाचार्यः वदति, इदं तु हरेः वचनं न स्वीकर्तव्यं। कुतः? पाणिनिरेव टेः इत्युक्तवान्, विभक्तिं प्रयुक्तवान्। ज्ञाप्रातिपदिकात्
अर्थोदधातुरप्रत्ययः प्रातिपदिकं प्रातिपदिकादुपरि किं भवति तत्र सुप्ति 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 सौजसस्तमो सौ वदन्तु ज्ञेभ्यां व्यस् ngसेभ्यां व्यस् ngसोसां ञोस्तुप् न सौजसमुट्ट इत्यादयः एकविंशतिः विभक्तयः भवन्ति। एवं सति अस्य तु प्रातिपदिकसंज्ञायाः अभावे टेः इति कथम् उक्तवान्? वाक्यस्य टेः प्लुत उदात्तः इति खलु सूत्रम्। अतः इदमपि हरिणा उक्तं तु आपाततः वस्तुतः पाणिनि परिभाषितमपि साधुएव इत्युक्तमस्ति। अत्र बहवन्ये विचाराः सन्ति। अनन्तरं एतैः तत्र प्रयोजनं नास्ति व्याकरणशास्त्रस्य इति अंशः उक्तः मया पूर्वपक्षे त्यक्तं। तत्र रक्षोहागम लघ्वसन्देहः प्रयोजनम् इत्युक्तमस्ति। तत्र रक्षार्थं व्याकरणं तत्र मया पूर्वमेव उक्तमस्ति। किं लौकिकवाक्यानां रक्षा क्रियते वा वैदिकवाक्यानाम् ऊहः मीमांसाशास्त्रेणैव ऊहः ज्ञातुं शक्यते। ऊहः नाम ज्ञायते किल। तत्र सूर्याय जुष्टं निरूपयामि अग्नेये जुष्टं निरूपयामि इत्यत्र किमपि भवतां क्लेशः भवति चेत् वदन्तु, समापयामि। नावगम्यते चेत् पृच्छन्तु, नावगम्यते चेत् पृच्छन्तु। अहं जानामि, कष्टं जानामि किल। मम अज्ञातं विषयम् अहं वदामि चेत् कियत् कष्टं भवति अहमपि जानामि। तत्र किं उक्तमस्ति? ऊहः मीमांसाशास्त्रसिद्धैः न्यायैरेव ऊहः ज्ञातुं शक्यते। तत्र व्याकरणशास्त्रं किं करिष्यति? तत्र अग्नये इत्यस्ति किल, सूर्यये इति वक्तुं शक्यते वा? व्याकरणशास्त्रज्ञानम् अस्ति चेत् सूर्याय वैयाकरणाः अपशब्दं कदाचिदपि न वदन्ति। किं वदन्ति? प्रक्रिया कथनकाले अनिष्टं रूपं स्यात् इत्येव वदन्ति। मया उक्तं तत् अहं वैयाकरणो नास्मि इति कृत्वा। तत्र सूर्याय इति ऊहः क्रियते, तत्र व्याकरणं नियामकम्। आगमः, तत्र आगमविषये बहु विचारः कृतः। आगमः व्याकरणस्य प्रयोजनम् इति एकः पक्षः, आगमः प्रयोजकः इति अपरः पक्षः। उभयमपि तत्र खण्डितमस्ति। साक्षात् खण्डनं किम् इति चेत् सकृच्छ्रुतं पदं सकृदेव अर्थं गमयति। रक्षोहागम लघ्वसन्देहः प्रयोजनम् इत्यत्र प्रयोजनशब्दः अन्यत्र फलपरतया अन्वेति, एकत्र तत्र प्रयोजकपरतया अन्वेति। यद्यपि शब्दः साधु उभयत्र, परन्तु सकृत् श्रुतं पदमिदम्। अयं दोषः पूर्वपक्षिणा उक्तः। तदपेक्षया कश्चन महान् दोषः अस्ति, असन्देहः इति यद् वैयाकरणैः प्रयोजनम् उच्यते तद् न युक्तं। कुतः? पृषति स्थूलपृषति क्षुद्रपृषति इति वेदे वर्तते। पृषति स्थूलपृषति क्षुद्रपृषति इति प्रयोगः। तत्र तु कर्मधारय समासो वा बहुव्रीहि समासो वा इति विचारः। कर्मधारयोपि तत्पुरुषः, तत्पुरुषः समानाधिकरणः कर्मधारयः। कर्मधारय समासः अत्र स्वीक्रियते चेत् किम् इति चेत् तत्र अन्त इति अनुवर्तते समासस्य इति सूत्रं। तेन उदात्तस्वरः, स्वरः इति शब्दः उदात्तस्यैव नाम, स्वरः इति शब्दः उदात्तस्यैव नाम। तर्हि अन्तोदात्तत्वं लभ्यते। अन्तोदात्तत्वं लभ्यते चेत् इतरेषां वर्णानाम् उदात्तः न भवति। अनुदात्तं पदम् एकवर्जम् इति किल अनुशासनं। तर्हि तत्र अन्तोदात्तत्वं लभ्यते तत्पुरुषसमासस्थले। स्थूला पृषति, पृषत् शब्दस्य लक्षणया पृषद्वती इत्यर्थः। स्थूल पृषद्वती इति अर्थवर्णनं तदानीं कर्तव्यं स्यात्।
बहुव्रीहि समासः स्वीक्रियते चेत् स्थूला प्रशन्ति यस्याः सा बहुव्रीहौ प्रकृत्या पूर्वपदम् इति भवति तथैव अस्ति वेदे। अतः यथा तत्र स्थूलपृषति इत्यत्र स्थूलशब्दोत्तर स्थूलशब्दे तत्र द्वितीय आकारः वर्तते किल, अकारस्य उपरि उदात्तस्वरः वर्तते, अत्र उदात्तस्वरः एव वेदे श्रूयते इति कृत्वा बहुव्रीहिसमासः एव ग्राह्यः इति तु व्याकरणेन एव ज्ञायते इति चेत् तत्रापि मीमांसा न्यायपरिचयेनैव ज्ञायते इत्यादिकं पूर्वपक्षिणा उक्तम्। अत्र सिद्धान्तः उच्यते अन्ये विषयाः त्यज्यन्ताम्। तत्र रक्षोहागमादयः प्रयोजन रक्ष ऊह आगमादीनि प्रयोजनानि भवन्तु, अन्यानि भी प्रयोजनानि भगवता भाष्यकारेण भाषितानि। सर्वस्यापि समाधानम् अत्र उच्यते। सर्वत्रापि समाधानम् अत्र उच्यते। व्याकरणशास्त्रं विना अयं निर्णयः न भवति, अयं निर्णयः न भवति। मीमांसाशास्त्र परिचयेन इदं भवति इति वक्तुं न शक्यते। व्याकरणशास्त्रेणैव स्वरनिर्णयः भवति। मीमांसाशास्त्रेण व्याकरणशास्त्रेण स्वरादिनिर्णये जाते सति मीमांसाशास्त्रं तदनुसारेण युक्तिप्रदर्शनं करोति। अतः व्याकरणशास्त्रस्य प्रयोजनं भवति। सकृच्छ्रुतम् इति न्यायविरोधः भवता उक्तः किल, सोऽपि न भवति। कुतः अयं न्यायः एव नास्ति, अयं न्यायः एव नास्ति। सकृच्छ्रुतम् इति सर्वेपि वदन्ति, सर्वेपि त्यजन्ति। अस्य न्यायस्य इदं महत्त्वम् अस्ति। सकृच्छ्रुतम् इति सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इति न्यायः सर्वेषु शास्त्रेषु वर्तते। अयं न्यायः सर्वैरपि आद्रियते, सर्वैरपि त्यज्यते, परन्तु तत्त्वचिन्तामणिकारैः अयं न्यायः त्यक्तः। भाट्टर् एवं सत्यं तदेव वदामि। भाट्टरहस्यकारेण, भाट्ट दीपिकाकारेण, खण्डदेवाचार्येण तु गङ्गायां घोषः इत्यत्र यथा वा वृत्तिद्वयेन अर्थज्ञाने अर्थद्वयज्ञाने जातेपि बोधे द्वित्वं नास्ति, बोधे द्वित्वं नास्ति, तद्वत् सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इत्यत्र अर्थविषयक उपस्थितिं जनयति इति नार्थः, अर्थविषयक बोधं जनयति इत्यर्थवर्णनं क्रियते चेत् कोऽपि दोषः नास्ति इति रीत्या यदि वयं ब्रूमः तर्हि को दोषः? अत एव भगवतः भाष्यकारेणापि स्वरूपाणाम् एकशेष एकविभक्तौ इत्यत्र भाष्ये एतद्विषये एतद्रीत्या विचारः कृतः। रामश्च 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 रामाः स्वरूपाणाम् एकशेष एकविभक्तौ। अस्तु, तद्विषयेपि वक्तव्यं बहु अस्ति, एकैकविषयेपि वक्तव्यं बहु स्यात्, परन्तु अत्र समयानुसारम् अहं वक्ष्यामि। अनन्तरं व्याकरणशास्त्रस्य निर्मूलत्वम् इति प्रश्नः मया किमपि त्यक्तं चेत् भवन्तः पृच्छन्तु, अस्य प्रश्नस्य समाधानं नोक्तमिति प्रष्टव्यं। व्याकरणशास्त्रस्य निर्मूलत्वम् इति प्रश्नः। एते वदन्ति व्याकरणशास्त्रस्य व्याकरणान्तरमेव मूलं खण्डदेवाचार्यस्य मते। यद्यपि तस्मादियं व्याकृता वागुद्यते इति श्रुतिः मूलं, तदपि स्वीक्रियते आचार्यैः, परन्तु ततः प्राक् खण्डदेवाचार्य एवम् उच्यते, शब्दास्तावत् श्रोत्रग्राह्याः, परन्तु व्याकरणशास्त्रं किं करोति इति चेत् तत्र साधुशब्दज्ञानं जनयति। शब्दः साधुत्वविशिष्टतया ज्ञायते, तस्मिन् अंशे व्याकरणशास्त्रं सहकारी भवति। यथा कश्चन रागविवेकवान् भवति, बहुवारम् अभ्यासं कृतवान्,
अहं सङ्गीतं न जानामि, बहुवारम् अभ्यासादिकं कृत्वा रागविवेकं प्राप्तवान्। सः तावत् एकं वाक्यं शृणोति चेत् झटित्ये वदति एतद् रागविशिष्टं श्रीरागविशिष्टम् इदं श्री इति रागविशेषः एवं जानाति। रत्नपरीक्षां करोति किल, बहुवारम् अभ्यासं यः करोति सः तादृश अभ्यासजनित विवेकवान् भवति। अतः रत्नं यदा पश्यति तदानीमेव इदं मरकत रत्नम् इति मरकतत्ववेषेण जानाति। तद्वत् अभ्यासः कश्चन व्याकरणाभ्यासः एकः, अर्थबोध जनन प्रयुक्त्या च नाम व्याकरण अभ्यासः कृतः। अनन्तरम् अयं शब्दः उच्यते चेत् अयमर्थः ज्ञायते इति बहुवारं ज्ञातवान्। अनन्तरं कश्चन शब्दः तेन गृहीतश्चेत् झटित्येव अयं शब्दः अस्मिन् अर्थे साधुः इति जानाति। एवञ्च प्रत्यक्षमेव प्रमाणम्। अस्य व्याकरणान्तरं मूलम्। तदानीं प्रश्नः, अष्टकाः कार्याः इति स्मृतिवाक्यम् अस्ति। अस्याः स्मृतेः मूलं किम्? वेदः। व्याकरणस्य मूलं किं? व्याकरणान्तरं। तर्हि अन्धपरम्परा स्यात्। व्याकरणं व्याकरणान्तरम्, अन्धेनैव नीयमानः। तत्र व्याकरणं व्याकरणान्तरमूलकं, तद्व्याकरणं व्याकरणान्तरमूलकम् इत्युक्तौ तथा नास्ति। शब्दस्वरूपज्ञाने व्याकरणस्य अपेक्षा नास्ति, साधुत्वज्ञाने व्याकरणस्य अपेक्षा अस्ति इति कृत्वा भेदः वर्तते। अष्टकाः क्रियाविशेषाः अदृष्टसाधनत्वेन अस्माभिः न ज्ञाताः। केनापि ज्ञातः वा? अष्टकाः क्रियन्ते चेत् अदृष्टं भवति, पुण्यं भवति, केनापि न ज्ञातम्। अदृष्टसाधनत्वेन अष्टकाः न ज्ञाताः, अतः तत्र तु वेदमूलकत्वम् अपेक्षितम्। अयं शब्दः अमुम् अर्थं बोधयति इति अंशः वेदेन वक्तव्यो वा? तथा नास्ति। तस्मादियं व्याकृता वागुद्यते इत्यस्ति किल, तस्य का गतिः चेत् तत्र तु नियमार्थं साधुशब्दप्रयोगः एव कर्तव्यः। अयमेव साधुः, अयं साधुः न। यतः इन्द्रः किं कृतवान्? बृहस्पतेः सविधे गत्वा प्रतिपद अध्ययनं कृतवान् वा? इन्द्रश्च बृहस्पतिश्च वक्ता इन्द्रश्च अध्येता नान्तं जगाम इति अस्ति किल। अतः तेन किं ज्ञायते? शब्दस्वरूप ज्ञानम् इन्द्रस्यापि नास्ति। सर्वेपि शब्दाः इन्द्रेणापि न ज्ञाताः। नान्तं जगामि इत्यस्ति, परन्तु इन्द्रेण इदं ज्ञातुं शक्यते किल। अयम् इन्द्र ज्ञातुं न, इन्द्रस्तु महान्, इन्द्रेण इदं कर्तुं शक्यते किल। अयं साधुशब्दः, अयं साधुशब्दो न इति विवेचयितुं शक्यते। तदे तस्मादियं व्याकृता वागुद्यते नाम इन्द्रः तथा विवेकपूर्वकं शब्दान् तत्र किं भवति निर्मितवान् इति तत्र लभ्यते। अयम् अर्थः तत्र स्वीक्रियते। अन्योपि विषयः वर्तते। प्रयोगनियमः वर्तते। कश्चन प्रश्नः क्रियते पूर्वपक्षिभिः, म्लेच्छभाषा अध्ययनं न कर्तव्यम्। अस्माभिः भाषणकाले म्लेच्छभाषां विना अन्यत् नागच्छति। बहवः शब्दाः ते एव आगच्छन्ति। वयं तु म्लेच्छभाषायां निष्णातः न भवामः, तथापि सैव भाषा आगच्छति। तत्र न म्लेच्छितवै इत्यस्ति किल इति चेत् तत्र उच्यते न म्लेच्छितवै इत्यस्य कोऽर्थः? अपशब्दो न वक्तव्यः इत्यर्थः। म्लेच्छभाषा न वक्तव्या इति नार्थः। न म्लेच्छभाषां शिक्षेत इति पृथक् तत्र निषेधः वर्तते। न म्लेच्छितवै इत्यत्र अपशब्दो न कर्तव्यः इत्यर्थः, इत्येव अर्थः। कुतः इदं ज्ञायते इति चेत् भाष्यकारेण उदाहृतं शतपथब्राह्मणवाक्यं ते सुराः
हेलयः हेलयः इति वदन्तः परा बभूवुः तस्मात् न म्लेच्छितवै नापभाषितवी इति अपपाठः न म्लेच्छितवै तत् म्लेच्छोः वा एष यद् अपशब्दः उपसंहारे वर्तते हेलयः इति हे अरयः इति प्लुतः प्रगृह्याः अचि नित्यम् इति प्रवर्तेत न प्रवृत्तम् अरयः इति वक्तव्ये अलयः इत्युक्तमस्ति एवञ्च अपशब्दः एव तत्र खण्डितः न तु म्लेच्छभाषा खण्डिता तर्हि तु म्लेच्छभाषायाः स्वीकारः भवति वा चेत् म्लेच्छभाषायाः कथने प्रत्यवायः अस्ति वा न वा इति चेत् म्लेच्छभाषायाः कथने प्रत्यवायः वर्तते अपशब्दस्तावत् आहिताग्नि अपशब्दं प्रयुज्य सारस्वतीम् इष्टिं निरूपयेत् इति एकं वाक्यमस्ति याज्ञे कर्मणि नियमः अन्यत्र अनियमः महाभाष्यकारेण प्रयुक्तम् इदं वाक्यमस्ति का गतिः इति चेत् ओहो ज्योतिष्टोमयागे याज्ञे कर्मणि नियमः अन्यत्र अनियमः इति वाक्यमस्ति तर्हि अपशब्दः न प्रयोक्तव्यः इति अन्यत्र उक्तमस्ति याज्ञे कर्मणि नियमः अन्यत्र अनियमः इति किमर्थम् उक्तमस्ति व्यर्थं किल किम् अस्ति तत्र कश्चन अपशब्दं न प्रयुङ्क्ते किञ्चित् अक्षि इङ्गितादिना चेष्टादिना कार्यं करोति इति मन्यतां यागकाले अपशब्दः न प्रयोक्तव्यः एवं चेष्टां करोति तस्य निवारकमिदं वाक्यम् अपशब्दः न प्रयोक्तव्यः इति अन्यदेव वाक्यमस्ति एतादृशविचाराः तत्र आचार्यैः तत्र उपात्ताः सन्ति अन्यदपि नूतनं विषयं वदामि तत्र यस्तु प्रयुक्ते कुशलो विशेष इत्यपि कश्चन वाग्योगवित् दुष्यति चापशब्दैः इत्यस्ति वाग्योगवित् दुष्यति चापशब्दैः नाम साधारणजनः अपशब्दं प्रयोक्तुं शक्नोति वाग्योगवित् नाम यज्ञकर्म यः करोति सः इत्यर्थः तत्र उपसंहारे तादृशवाक्यम् अस्ति अस्तु तत्र नूतनं कञ्चन विशेषं तत्र खण्डदेवाचार्यः उक्तवान् सुष्ठु प्रयुक्तः शास्त्रान्वितः इत्यस्ति किल एवं तत्र शास्त्रशब्दः व्याकरणपरः तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्य व्यवस्थितौ इत्यत्र शास्त्रशब्दः वेदपरः अत्र तु शास्त्रशब्दः विद्यास्थानपरः तत्रापि व्याकरणपरः अतः व्याकरणं तावत् व्याकरणान्वितः यः शब्दः स एव स्वीकर्तव्यः इति तु लभ्यते कृष्णशं वासः इत्युक्तं किल तथा प्रयोगः कथं वर्तते इति चेत् बहुलं छन्दसि इति पाणिनिना उक्तमेव वर्तते बहुलं छन्दसि इति तर्हि जनिकर्तुः प्रकृतिः इत्यत्र का गतिः इति चेत् अयं तु आर्षप्रयोगः आर्षप्रयोगाः सर्वेपि समर्थनीयाः इति न सीतायाः पतये नमः नागेशेन किम् उक्तं सीतायाः पतये नमः आर्षप्रयोगः इत्येव उक्तमस्ति तत्र आचार्येण भट्टोजिदीक्षितेन पतित्वार्हः इति अर्थवर्णनं कृतं पतिः समास एव इति सूत्रविरोधम् आशङ्क्य प्रोषिते पतौ इति किञ्चित् वाक्यम् आधृत्य पतिशब्दः तत्र पतित्वार्हपरः इत्युक्तमस्ति एवं रीत्या व्याकरणशास्त्रस्य गतिः महती वर्तते तत्र तु केचन अंशास्तु ऋषिप्रयोगेण साधनीयाः कन्यायाः कानीन च कन्याशब्दस्य निष्पत्तिः कथं वर्तते आचार्येण पाणिनिना प्रयुक्तत्वादेव केचन शब्दाः तत्र स्वीक्रियन्ते भगवता भाष्यकारेण भाषितत्वादेव केचन शब्दाः स्वीक्रियन्ते उदाहरणं वदामि तत्र टाब्रुचि इति सूत्रमस्ति टाब्रुचि इति न वक्तव्यं टाब्रुचि अच्छि किल टाब्रुचि इति सूत्रं रुचि टाब् भवति चतुष्पदा त्रिपदा गायत्री भवति किल
परन्तु मनोरमायां पश्यन्तु भगवता भाष्यकारेण तथा लिखितमस्ति तत्र चतुष्पदी त्रिपदी इत्यपि भाषितमस्ति स्वीक्रियते। कोसौ अनुमानः इति भगवता भाष्यकारेण भाषितं। कोसौ अनुमानः इति करणाधिकरणयोश्च ल्युट् भवति, भावे ल्युट् भवति, अनुमानः इति कथं भवति? नपुंसकलिङ्गमे भवति किल अनुमानः इति भाष्यकारेण भाषितम्। एवञ्च इदं तु स्वातन्त्र्यं मुनीनां वर्तते, तावता एतादृशस्वातन्त्र्यम् अन्येष्वपि शास्त्रेषु वर्तते, अन्येष्वपि शास्त्रेषु वर्तते। कुतः तत्र व्याकरणप्रणेतॄणाम् इति प्रयोगः अपि अस्ति वा द्रष्टव्यं। व्याकरणस्य प्रणेतॄणां तत्र कुतः नास्ति इदं सर्वम् इति। अतः समयः जातः, इतोपि केचन अंशाः त्यक्ताश्चेत् पृच्छन्तु। असन्देहः इत्यस्ति किल, तत्र सामान्यतः मया समाधानम् उक्तमस्ति। किमपि त्यक्तं वा? समाधानं किमपि त्यक्तं चेत् लाघवं, मया तु प्रश्नः एव न कृतः। लाघवार्थम् इदं व्याकरणम् इति ते वदन्ति। इदं तद् लघुत्वं, रक्षोहागम लघु असन्देहः। लघुत्वं तत्तु पूर्वपक्षः, साधारणपूर्वपक्षः। मीमांसा व्युत्पादितन्यायैरेव तत्र लाघवं सम्पाद्यते इत्युक्तमस्ति। अन्ते एकं वाक्यं वदामि, त्यक्तुमेव न शक्यते, भवन्तः त्यक्तुमेव न शक्यन्ते। तत्र अभियुक्तः इति कश्चन शब्दः वर्तते किल, अभियुक्ताः एवं वदन्ति इति। अभियुक्तत्वं नाम किम्? अभियोगः। अभियोगो नाम लोके अन्यस्मिन् अर्थे प्रयुज्यते। अभियोगो नाम व्याकरण अभ्यासजनितेन ज्ञानविशेषेण लक्ष्यान्तरज्ञानम् एव अभियोगः। लक्ष्यान्तरज्ञानम् अत्र किं भवति? आचार्याः पाठयन्ति रामशब्दः, राम सु, अनन्तरं किं भवति? सस्यजुषोरुः भवति वा? सस्यजुषोरुः रेफः भवति, अनन्तरं किं भवति? खरवसानयोर्विसर्जनीयः भवति रामः इति तत्र। अनन्तरं घटः, पुनः वदन्ति वा? न वदन्ति। अयम् अभ्यासः यदि जायते तेन किं भवति? अन्यस्मिन् अपि लक्ष्ये प्रवृत्तिः स्वतः भवति किल। इदमेव अभियुक्तत्वम् इति शब्देन उच्यते। भवन्तः इदं ज्ञात्वा स्थापयन्तु। अभियुक्तानां वचः प्रमाणम् इति तत्र लिखन्ति किल, तत्र तत्त्वम् अभियोगविशेषात् स्यात् इति जैमिनिसूत्रं। तत्र इदं व्याख्यानं वर्तते। एवं बहवः अंशाः सन्ति। इतोपि भवतां विषये कष्टं दातुम् अहं नेच्छामि। अहं वस्तुतः समापयामि। एतादृशसन्दर्भः मम दत्तः इति कृत्वा मम स्वल्पज्ञानेन यत्किमपि व्याकरणशास्त्रम् आश्रित्य किञ्चित् उक्तमस्ति मया। तदर्थं तत्र ज्ञाने यद् मान्द्यं न्यूनता अस्ति, तदर्थं क्षमां प्रार्थयामि ज्येष्ठानां विदुषां सकाशे अहं क्षमां प्रार्थये। ये केचन विषयाः अबाधिताः स्युः गुरूणाम् अनुग्रहेण, विशिष्य मम मित्रस्य, सः मित्रं भवति, मित्रो नाम सूर्यः, कुलदीपकः, सः धन्यवादार्हः। नमस्कारः, प्रणमामि। विद्वत् सरस्वती कीदृशी भवति इति वयम् अत्र पश्यामः एव। भवतां विनयशीलता, भवतां विद्वत्ता अस्माकं कृते सदैव प्रेरणास्पदा। भवन्तः कदाचित् विद्यार्थिनः जानन्ति एव, भवतां चयनसमयेपि आचार्याणां दर्शनं जातं स्यात्। माननीयकुलपतिवर्यैः श्रीनिवासवाग्खेडी आचार्यैः काचित् शास्त्रपोषकमण्डली संरचिता। तत्र इमे आचार्याः अध्यक्षाः भवन्ति। एतेषां दिशानिर्देशने एव इदानीं तत् सुचिन्तितम् आसीत् कुलपतिवर्यैः, तद् क्रियान्वयितं जातम्। अतः भवद्भ्यः वयं प्रणतिततिं समर्पयामः। पुनश्च एते विद्यार्थिनः शास्त्रीय
भवतः विषयः एकघण्टा अतः तत्र मूकस्य गुडरसस्वादैव भवतां श्रीचरणेषु वयं भवतां वैदुष्यं भवतां यत् सारल्यमस्ति तन्मनसि निधाय वयं कृतकृत्यताम् अनुभवामः। ततस्ततः एते विद्यार्थिनः स्वगृहात् दूरम् आगत्य शास्त्रशिक्षणवर्गे भागं गृहीतवन्तः। गृहे दूरवशात् किञ्चित् कष्टं तु भवत्येव, भवन्तः संरक्षकाः अपि भवन्ति अस्माकम्। अतः यदि छात्राः किञ्चित् निवेदयितुम् इच्छन्ति, सुखं दुःखम् आवास भोजनावास इति व्यवस्था मध्याह्ने एव, तर्हि देवप्रयाग परिसरस्य विद्यार्थिनः इदानीं शृणुमः, ते अत्रैव सन्ति। ततः ते इदानीं ते यदि किञ्चित् निवेदयितुम् इच्छन्ति तर्हि देवप्रयाग परिसरे एकवारम् अन्म्यूट् कृत्वा यदि आत्मनः अनुभवं किञ्चित् व्यक्तीकर्तुम् इच्छति कोऽपि कापि वा। साहिल जी, साहिल महोदय, जनार्दन सुवेदी जी। राजीव गांधी परिसरे तावत् कश्चन कार्यक्रमः अस्ति, इदानीं तदर्थम् एते छात्राः तत्र प्रेषिताः। ते श्रुतवन्तः किञ्चित् कालं, पुनः पूर्वनियोजितकार्यक्रमवशात् ते गतवन्तः। एतत् सर्वम् अस्माभिः लैव् अपि प्रसारितं, ते समयम् अवकाशं प्राप्य श्रोष्यन्ति। कृपया अनम्यूट् कुर्वन्तु। न सर्वमस्ति, व्यवस्थितमस्ति। तर्हि अत्रत्यः विद्यार्थिनः यदि किमपि ज्ञापयितुम् इच्छन्ति। हाँ, अनम्यूट् कुर्वन्तु कृपया। परीक्षा कथम् आसीत् भवताम्? अस्तु। न सा आगच्छति बालिका इदानीम्। अस्माकं श्वस्तनीयं पूर्वाभ्यासमपि सम्पादयामः। हेलो, वदतु। नमांसि। आम्, अद्य सम्यक् व्याकरणविचाराः बहवः श्रुताः। भवत्याः नाम वदतु प्रथमं। मम नाम मुक्ता इति, शृङ्गगिरिपरिसरे न्यायविभागे पठन्ती अस्मि इदानीं। तत्र व्याकरणविचाराः बहवः श्रुताः। व्याकरणशास्त्रस्य न्याये सञ्चारः भवति इति अनुमातुं शक्तं। पुनः न्यायशास्त्रस्य व्याकरणे सञ्चारः प्रत्यक्षः। तत्र अनवस्थायाः यदा उक्ताः तदानीम् इमानि शास्त्राणि परस्परं सम्बद्धानि ज्ञातं। व्याकरणे मूलभूतज्ञानस्य अभावात् अधिकं मया अवगन्तुं न शक्तं, किन्तु यत्र अवगन्तव्याः विचाराः आगताः तत्र प्रयतितम् अवगन्तुम्। समीचीनं वर्गव्यवस्थाविषये किञ्चित् वक्तुम् इच्छति वा मुक्ताजी? भवतां सा जे इति लिखितमस्ति। मुक्ता? आम्, वर्गव्यवस्था निमित्तं यदि किञ्चित् वक्तुं ज्ञापयितुं परामृष्टुम् इच्छति। अत्र वर्गस्य व्यवस्था इति वा? आम्। आम्, अत्र वर्गस्य व्यवस्था एव अस्ति। प्रतिदिनम् आमासं यावत् प्रतिदिनं कक्षाः प्रचाल्यमानाः सन्ति।
पुनः कक्षासु अत्यन्तं प्रथितयशाः वीडियो प्रथित ऑन कर्तुं शक्नोति वा? मुक्ता वीडियो ऑन कर्तुं शक्नोति? श्रूयते? हेलो आं वीडियो नमांसि ऑन श्रूयते कर्तुं शक्नोति वा? नमांसि हाँ। वर्गस्य व्यवस्था अत्यन्तं समीचीना अस्ति। प्रतिदिनं कक्षाः प्रचाल्यमानाः सन्ति। बहूनि कार्याणि कारितानि सन्ति एतावता। बहुतरं सज्जतार्थं बहुतरं किमपि प्रदत्तमासीत् भोजनव्यवस्थां पृच्छन्ति आचार्याः। माध्यमेन भोजन यत्किमपि भोजन व्यवस्था कथमस्ति? भोजनव्यवस्थापि समीचीना अस्ति। भोजनव्यवस्था अत्यन्तं समीचीना अस्ति। अत्र ये पाचकाः सन्ति तेपि प्रीत्या सम्यक् कुर्वन्ति, सम्यक्। पुनः अनन्तरं परिवेषकाः अपि अत्यन्तं प्रीत्या परिवेषयन्ति। आवासव्यवस्था कथम् अस्ति? आवासव्यवस्थापि आमाम्, आवासव्यवस्थापि अत्यन्तं समीचीना अस्ति। वस्तुतः तद्वशादेव अत्र अध्येतुं प्रवृत्तिः भवति। तत्र अत्यन्तं समीचीनमस्ति इत्यतः एव। एवम्। अस्तु, समीचीनम्। धन्यवादाः। इदानीं भवन्तः धन्यवादः, नमांसि। प्रयाणं कर्तुं शक्नुवन्ति। श्वः भवतां पक्षतः शास्त्रार्थप्रदर्शनं भविष्यति। पुनश्च केचन विद्यार्थिनः विजेतारः भवन्ति, तेषां पुरस्कारप्राप्तिः, सर्वेषां प्रतिभागिताप्रमाणपत्रं, कस्यचित् एकस्य वा अनुभवकथनमपि भविष्यति। अतः कः करिष्यति एतत् सर्वं भवन्तः तत्र विनिश्चित्य व्यवस्थां पश्यन्तु। किञ्चित् यदा वयं निवेदयामः तदैव क्षणाभ्यन्तरे म्यूट् अन्म्यूट् कर्तुं भवन्तः प्रशिक्षणं प्राप्नुवन्तु, येन समयरक्षा स्यात्। साम्प्रतं भवतः वयं सौप्रस्थानिकं स्वीकुर्मः। इदानीम् एते श्वः अस्माकं कार्यक्रमस्य समयः 9:00 11:00 यावत् भवति। तन्मध्ये आरम्भे दीपदीपनात् सरस्वतीपूजनात् च परं कुलगीतं, तत्पश्चात् कार्यक्रमस्य स्वरूपं भवतां पार्श्वे आगमिष्यति। आरम्भे एव विद्यार्थिनां त्रयाणामपि वर्गाणां शास्त्रार्थप्रदर्शनं भविष्यति। अतः कः कौ के शास्त्रार्थप्रदर्शनं करिष्यन्ति इति भवन्तः जानन्तु। पुनः नामानि अस्माकं कृते तत् ते वर्गसंयोजकाः कथं कृतवन्तः इति मध्याह्ने सूचयन्ति माम्। तर्हि पुनर्मिलामः। सुखमस्तु, शिवमस्तु। धन्यवादाः। इदानीं भवन्तः मध्याह्ने कदापि आचार्यैः सह मेलिष्यन्ति, तत् किञ्चित् अनौपचारिकम् उपवेशनं कुर्मः। समयः कः? न भवतां क्वचित् गत्वा आगन्तव्यम् आसीत्। प्रायः 2:00 परं 3:00। सूपः पूपः सार्धद्विवादने अस्तु देवप्रयाग विद्यार्थिनः, पुनर्मिलामः श्वः। भवन्तः सर्वेपि सिद्धाः भवन्तु। वयमपि इदानीम् एतस्य सत्रस्य पर्यवसानम् अध्यक्षमहोदयेन कुर्मः। धन्यवादाः। साम्प्रतम् अस्माकम् आचार्यः प्रोफेसर् विष्णुकान्त् पाण्डेवर्यः प्रार्थ्यन्ते। श्रीचरणेषु किञ्चित् धन्यवादाञ्जलिं समर्पयन्तु। परम सम्माननीयाः आचार्याः, गुरुकल्पाः, काई देवनाथन महोदयाः, अच्च आचार्याः गणेश्वर नागझा महोदयाः, अच्च कुलदीप सर महोदयाः, अस्माकं विद्याशाखायाः समेपि आचार्याः, प्रियांश छात्राः। अद्य आचार्याणां व्याख्यानं श्रावम् अत्यन्तं तावत् अस्माकं उपकारः जातः। न केवलं भवन्तः छात्राः एव लाभान्विताः एतेषां व्याख्यानेन, वयमपि लाभान्विताः। यद्यपि विषयान् बहु
तावत् जानीमः वयं, तथापि आचार्याणां यथा उपस्थापनं अत्र तावत् न केवलं व्याकरणम् आसीत्, अत्र व्याकरणं न्यायदर्शनम् अत्र मीमांसादर्शनम् अत्र किं नास्ति इति तावत् अस्माभिः कल्पयितुं शक्यते। सर्वं यद् अत्र नास्ति तद् अन्यत्र नास्ति इति तावत् वक्तुं शक्यते। तादृशं व्याख्यानम् आचार्याणाम् आसीत्। अतः भवन्तं प्राप्य अयं परिसरः धन्यः, वयमपि धन्याः। अतः एकतन्त्रेण यतोहि कालः तथा नास्ति, अतः प्रणतिपूर्वकं भवतां कृते भवद्भ्यः कार्तज्ञं निवेद्य विरमामि।